శ్రీవారి కళ్యాణ ఉత్సవం. కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాలను మనసులో స్మరించుకోండి. వారి పేర్లు, ధర్మపత్ని పేర్లు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యాణాం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణాం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం कारयिष्ये. సర్వం శ్రీనివాసార్పణమస్తు.
शवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते यस्य द्रदवक्त्राद्याः पार्षद्याः परिषदं विघ्नं निघ्नन्ति सततं विश्वक्सेनन्तमाश्रिये श्रोतस्मार्तादिकं कर्मणिखलं येन सूत्रदं तस्मै समस्तवेदार्थविदे विघ्नसे नमः प्रतिस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्नवं प्राणानाम्याम् ओं भूः ओं भुवः ओं स्वः ओं माः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओं आपोज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरम् अस्यां शुभदौ अस्यदेव देवस्य भवतो नारायणस्य प्रियः पदे पुरुषोत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलापरिधिपरिस्ना सर्वोत्तन्त्रप्रसिद्धतं शान्तत्थं सगपुण्यावाचकर्म ऋष्ये ओं धारासप्तश्रमान् शेषु सरस्वरस्वरिभूर्देषु अभोविरह्णन् परिपादेश्ये गुणां नृत्तां तरङ्गं शर्मा यदमापशुवा शुदमा शान्ता शान्तमा शुवा शुदमा पोता पोतमा पुण्याः पुण्यतमा मेध्या मेध्यतमा अमृतां दर्शाः पोता ब्रह्म पवित्रेण पोता सूर्यस्य रश्मिः आपो वायुदकं सर्वं विश्वाभूतान्यापः प्राणावापः पशवापो नमापो मृतमापः सम्राडापो विराडापः स्वराडापः छन्दाविश्वापो ज्योतिविश्वापो यजोविश्वापः सत्यमापः सर्वा देवतापो भोर्भो स्वरापोम् अस्मिन् कुम्भे गङ्गा सतिथनावायामि एते शतं वर्णे सहस्रं यज्ञाः पाशाभिधाः पुत्रा तेभ्यो नन्द्रस्वतोविष्णुरिष्वे देवामुञ्चन्दमतस्तस्य वर्णमावाहयामि प्रेयसमावाहयामि रक्ताम्बरमावाहयामि यादस्मदावाहयामि वर्णाय नमः वर्णस्यैदमासनं वर्णाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि सर्वतीर्थेनं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धवं शुद्धं सर्वमङ्गलदायिना कर्षमाणसकर्मणा निर्विघ्नसमाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसंयुतं जयापतिं सङ्केतं पुष्पर्धवाहनं पूर्वाषाढोद्भवं देवं दक्षिणाकुमुच्येत् आग्नेयोऽस्माद्यदामेत्वाशेदात्तं यतोत्सम्भो वैराजन्ते सुतन्निधत्तां प्रेष्यां दिशोपदानामनादि यामे सुस्तान् दन्दान् दातु ओं भूः पद्मागारण्डले सक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रवतीमावाहयामि वामे ज्यामावाहयामि तत्पत्नीस्य सक्सेनस्येदमासनं यस्सक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणा तस्मान्यानुभासेता कर्मणान् विघ्नशान्ते आरम्भे कर्मणान् पुष्टे विज्ञानान् परसमाप्यजा कुर्यात् सविर्वारस्य विश्वक्सेनस्य पूजनं भगवद्भिरनुज्ञातः पुण्यः पुण्याहं वाचयिष्ये ओं वाच्यतां सपुण्याहं करोमि कुरुष्व स्वस्तप्रोक्षतम् अस्तु प्रजापतिप्रेतां प्रीतां भगवान् प्रजापतिः शाम्यन्त घोरान् शाम्यन्त पापान् शाम्यन्त वायुदेह शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्त घोराणि शाम्यन्त पापान् शाम्यन्त वायुदेह शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्त घोराणि शाम्यन्त पापान् शाम्यन्त वायुदेह शुभानि वर्धन्तां वर्धतां शुभानि ओं मतो देवाः मन्त्रनोतो विष्णुर्चक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानदेवतं समूढमस्य भागं सुरे त्रीणि पदाविचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्ये विष्णोः कर्माणि पश्यते यतो आवृतानि पश्यसे इन्द्रस्य यज्ञसखाः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवीव चक्षुरा तदं तद्विप्रासो वन्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा शरीरस्य प्रेगं सदे द्रविणोदा वीरवतिविषण्णो द्रविणोधाराः सदे दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्करुदपविषं यदा वै सूर्यवदैति अथ नक्षत्रं नैति यावत् तत् सूर्यगच्छेति यत्तदन्यं पश्येति तावत् गुरुयत्कार्ये स्यात् पुण्याः यवकुरुते ओं भूः अत्यपूर्वक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशना श्रोत्रं प्रसिद्धं शान्तत्वं स पुण्यावाचनं पुण्यां ब्रवन्तः ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तः ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तः ब्रवन्तु पुण्यां कर्मणोऽस्तु स्वस्ति न इन्द्रोर्धस्वास्नः पूषा श्वेदाः स्वस्ति नस्तार्क्ष्वरिष्ठेमि स्वस्ति न बृहस्पति ददातु ओं भूः अतिपूर्वक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशना श्रोत्रं शान्तत्वं स पुण्यावाचनं स्वस्तिं ब्रवन्तः ब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तः ब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तः ब्रवन्तु कर्मणे स्वस्ति रुद्ध्यास्व्येनं स्वं सद्यां तरं देवं तर्जयन्नोऽस्तु अनुराधान् हविषा वर्ध्यन्तः शतञ्जीवं सदस्वीराः ओं भूवति पुरोक्तनिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं
సండిల పరివేశన శ్రోత్తం ధ్రువశుద్ధత్వం శాంతత్వం సపుణ్యావాచర్మణి వృద్ధిం భ్రంతో అభ్రంతో కర్మరుద్ధతాం కర్మ వృద్ధిం భ్రంతో అభ్రంతో కర్మరుద్ధతాం కర్మణ వృద్ధిం భ్రంతో అభ్రంతో కర్మరుద్ధతాం వృద్ధి సమృద్ధి పుణ్యా సమృద్ధి ఆపోహిష్టామయోభోస్థాన ఊర్జేదాదన మహేరణ చక్షే యోపశుభదమారుదస్తస్య భార్యతేన ఉషతీరివ మాత్రః తస్మారంగమాభో సక్ష్యాయ జన్మధ ఆభోజనేధాజనః హిరణ్యవర్ణాశ్రుజः పావకాయాశ్జాతः కस्य భోజాసుంద్రः అగ్నియా గర్భం దద్రే విలోపాస్తానాపసగ్గుస్యానా భవంతు పవమానస్వర్జనः పవిత్రేణ విచర్షిణిः యః పోతా సపునాతమా పునంతమాదేవ జనాः పునంతమనవోధియా పునంత విశ్వాయవः జాతవేదः పవిత్రవతే పవిత్రేణ పునాహిమా శుక్రేణ దేవదిద్యతే అగ్నే క్రత్వా కథగం వృణు ఎత్తే పవిత్రమర్చుషి అగ్నే విదతమంతర బ్రహ్మతేన పునీమహే ఉభాభ్యాం దేవసవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతి దేవ్యాగాహాది యస్యై బహ్వే స్తనవా వితవృష్టాః తయామదంతః సతమాజ్యేషు వయగ్గస్యాం పతిహరేణాం వైశ్వానరోరస్సుభిర్మాప్నాతు వాతః ప్రాణేనేశ్వరమయో భూః ధ్యావా పృథివీ పయసాపయోభిः ऋतावरी अग्ने मापनीतां बृहद्भिस्सविदस्रुभिः वर्षिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा पुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषभिः संभृतकं सर्वकं सपोतपश्नाति स इदं मातरिश्वना पावमानीर्यो अध्येति ऋषभिः संभृतकं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूदकं पावमानी स्वस्तिनीः सुदगाहि पयस्वतीः ऋषभिः संभृतोऽर्थः ब्राह्मणे समृतं हितं पावमानेर्दिशन्तनः इमं लोकमधो अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्तिनीः सुदगाहि घृतश्च्युतः ऋषभिः संभृतोऽर्थः ब्राह्मणे समृतं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामुगं हिरण्मयं तेन ब्रह्मविदावयं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनीति सहमाप्नातु सोमस्वस्त्यावरुणः समीच्याः यमो राजा प्रवणाभिः पुनातु मा जातवेदामूर्जयन्त्वाप्नातु तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपदे दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेषणं शन्नो अस्तुद्यपदेः शञ्चतुष्पदे ओम शांति शांति शांतिः प्राच्याहान्ति देवार्तुजा मार्जयन्तां दक्षिणाजान्ति स्माथाः पितरा मार्जयन्तां प्रदीच्याहान्ति शीघ्राः पशवः मार्जयन्तां उदेहेच्छान्तिश्च पौषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायामिति यज्ञः संवत्सरो यज्ञमधर्मार्जयन्ताम् अधोधराधरैर्नागेभ्यो मार्जयन्ताम् वास्तोष्पदे प्रजानि हस्मान् स्वावेशानमिव भवानः यत्ते महे प्रजन्नो षट्वशन्ने तद्दपदे चतुष्पदे वास्तोष्पदे शग्मया सुखं सदा ते सक्षीमहि सैरण्यया गातुमत्याः आवह क्षेमोदयोगे वृण्णो यूजं पातस्तस्तभिस्तधानः अमीवः वास्तोष्पदे विश्वारूपाण्या विषन्ने सखा सुसेवयेधिनः अणोरणीयान् महत्वमहीयानात्मा गुहायान्नीतोस्तजन्तोः तमः कृतं वत्सति वीतशोको धातुः प्रसादान् महिमानिमीशं सप्तः प्राणाः प्रभवन्ति सप्ताः सप्ताच्य समिदः सप्तजिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहास्यां निहिताः सप्त सप्ताम् अतः समुद्रागर्यत् सर्वे सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयोरसाश्च तेनेष भूततिष्ठत्यन्तरात्मा वरुणान्मा सक्षरान्मा पुनः पाद्याचं समर्पयामि वरुणान्मा सक्षरान्मा यथा भाषा गुडभारं निवेदयान् तां पूर्ण समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
पुरोक्तनिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं प्रतिदेवतापूजाञ्जकरिष्ये ॐ षण्णो सत्तान्दसोर्जार्तां स्वयं भरग्रें तें दाया नागराजमावाहयामि सहशेषमावाहयामि शेषमावाहयामि अनन्तमावाहयामि प्रतिदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थं क्षतान् समर्पयामि हरिः ॐ स्वस्ति नोः वेदामश्विना भगः स्वस्ति देव्यैर्नरुणः स्वस्ति पूषां सरोदातनः स्वस्ति द्यावाः पृथिवी सचेतनाः स्वस्त्येः वायुं बभ्रामहे सौः स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्त्येः स्वस्ति आदित्यासोः वन्दनः विश्वेः देवानोः अद्या स्वस्तेः वैश्वानरोऽवसरग्निः स्वस्तेः देवाः वन्त्रिभुवः स्वस्तेः स्वस्ति नोः रुद्रः पात्वमसः स्वस्ति मित्रावरुणा स्वस्ति वत्यैरेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नोः अयते कृधि स्वस्ति बन्धा मनुजरेम सूर्या चन्द्रमसामिव पुनत्थदताघ्नता जानता सिंहमेमहि स्वस्ति नन्तार्क्षमृष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसखं समत्सु बृहद्यसो नाबुबारुहेम अंहो मुजामाङ्गिरा सञ्चयञ्च स्वस्त्याः त्रयं मनसा जदाक्षं प्रेतपाणिशरणं प्रपद्ये सुसंबाधे स्वभयन्नोऽस्तु शुभगं शुभम्
वैवाहिकोत्सकर्माङ्गम् आहारहोमकर्म ऋष्ये ओं यतोन्विन्द्रं सवाहां शुद्धं शुद्धेन साम्नाः शुद्धैरक्तैर्वाह रुद्धांशं शुद्धाशीर्वाहान्मुक्तु मयि देवाद्रेणमाजन्तां मय्यासीनस्तमयि देवौति देव्या होता रामहन्तपूर्वैरिष्टाः स्याम तन्मासुवीराः मह्ये जन्तुम्यान् हव्याकूर्तिस्सत्यामनसोम्यस्तु ये नामानिगाहं कथमच्चनाहं विश्वे देवासो अधिवोचता मे धन्यमानमस्यामेभ्यां माता पृथ्वी तोकदाता भूतस्य धनेन सौम्या दक्षिणा होतुंसदे जातवेद भुवनश्रेतहिंसतपसोज्जनिष्यते अग्निमश्वर्थादिहव्यवागुं समीगर्भाज्जनेन व्योमयो भूः घृतः प्रदिगो हृदयो निरग्नि गदैः समिद्धोगतमस्यान्नं घृतः पृषस्त्वा पुरुषो बन्धगतं देवेभ्यो हव्यं मनप्रजानन् आयुः प्रजागमरीमस्मादेशस्रदीदिनोदरोणे ऐतेन मन्यस्व नमतेन मन्यस्व सरस्तेन मन्यस्व देशे तप्तस्व ब्रह्मज्ञानं ब्रह्मप्रसादिमस्रच वेनावः सबुद्ध्यामासविष्टा सस्यानुमतशिवः ब्रह्माणमावहयामि प्रजातिमावहयामि पितामहमावहयामि हिरण्यगर्भावहयामि ब्रह्मणेन महायदमासनं सोमो धेनुं सोमोरन्तमान् सोमो वीरं कर्मणं दातु साधन्यं थिगं सभें पितृश्रवणं यदा तस्मै ओं भू सोमावाहयं भूरज्ञाङ्गमावाहयं स्वन्दुमावाहयामि ओं भूर्भुवस्वश्चन्द्रमावाहयामि सोमाय नमस्सेदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्ध्यत्वन्नागसविष्टेजमानोऽस्तु सप्तर्षीणागं सुतामत्रवस्तत्रिवं यज्ञं यजमांशदेहि ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्ध्यत्वन्नागसविष्टेजमानोऽस्तु सप्तर्षीणागं सुतामत्रवस्तत्रिवं यज्ञं यजमांशदेहि ओं प्रोक्ष पवित्रेः स्तो वैष्णव्ये स्तो अग्निः स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः परसरस पवित्रेः स्तो वैष्णव्यो देवसवितप्रसोपनात् त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्वी विष्णवे नमः विष्णोऽस्तु पोसि दक्षिणतो विष्णोऽस्तु पोसि पश्चिमतो सप्तान् देवेभ्यः विष्णोऽस्तु पोसि कृतासि घृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः सन्दस्व ब्रह्मण्णवः प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावध्यत्तन्नागसविष्टे यजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रयं यज्ञं यजमांशदेहि ओं प्रणय सोमापः प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावध्यत्तन्नागसविष्टे यजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रयं यज्ञं यजमांशदेहि ओं प्रणय दक्षप्रणितौ ब्राह्मीण तीर्थेन प्रजातिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयमग्निमावाहयं सोममावाहयमग्निमावाहयं सोममावाहयामि अग्निशोमावाहयं प्रजातिमावाहयं ब्रह्माणमावाहयं इन्द्रमावाहयं सोनावाहयं मर्तमावाहयं रुद्राणावाहयामि औपापस्पृश्य ओं श्री महाविष्णुमावाहयं बृहस्पतिमावाहयं मित्रमावाहयं वरुणमावाहयं ऐत्यानावाहयामि अश्विनामावाहयं पुषणमावाहयं कक्षमावाहयं कक्षसोमावाहयामि औपासने यज्ञमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आजभागे प्रजापतिष्ठनपामि इन्द्राष्टनपामि अग्नेष्टनपामि सोमाष्टनपामि अग्नेष्टनपामि सोमाष्टनपामि अग्निशोमाहाभ्याण्डष्टनपामि प्रजापतिष्ठनपामि ब्रह्मणेष्टनपामि इन्द्राष्टनपामि वसुद्भ्योष्टनपामि मरुद्भ्योष्टनपामि रुद्रेभ्योष्टनपामि अपोपस्पृश्य ओं श्री महाविष्णुवेष्टनपामि मित्राष्टनपामि वरुणाष्टनपामि आदित्येभ्यो जुष्टनपामि यस्यभ्याण्डष्टनपामि पूष्णेष्टनपामि कक्षाष्टनपामि सोमाष्टनपामि औपासने यज्ञाष्टनपामि यज्ञदिश्वेभ्यो देवेभ्योष्टनपामि सर्वदेवेभ्योष्टनपामि आज्यन्त्रिप्रतिश्रयामि चरन्त्रिप्रतिश्रयामि अग्ने ज्योतिषि अग्ने ज्योतिषसमितः स्वाहा अमृतमस्वारुणमसि अन्तर्दमृक्षान्तर्धारातयः प्रतिष्ठारक्षप्रतिष्ठारातयः चिक्विस्वाप्नः त्वच्छिद्रेण पवित्रेण वसोत्सुरसरस्वती स्वाहा वाक्पतिस्वाप्नः त्वच्छिद्रेण पवित्रेण वसोत्सुरसरस्वती स्वाहा देवस्वासविताप्नः त्वच्छिद्रेण पवित्रेण अध्यक्ष अक्षताजरिभिरिमामे समुद्राष्टमदंशांत वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्नेय नमः जातवेसे नमः सोहसे नमः वृप्रसे नमः पंक्तिरासे नमः सर्पणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः ऐतेन मन्यस्वा नुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितप्रसवा षष्ठशतसहस्राहानितमक्षमर्भदमानया ऐन्त्येत्मात्मा जातवेदस्तेनेध्वस्तवध्येजास्मान् प्रजापशु ब्रह्मोत्थेनान्नाद्येन
समेधयास्मिन् औपासनाग्नि ब्रह्मन् संविद्धं मादास्ते आधस्वा समेधय स्वाहा वायुव्यादाग्नेयान्तं प्रजापते स्वाहा नित्यादेशानान्तम् इंद्राय स्वाहा अग्नेये स्वाहा सोमाय स्वाहा अग्निशमाभ्याग स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा औपस्पृश्य ओम श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा असिभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदे सोमाय स्वाहा औपासने यज्ञाय स्वाहा यज्ञेदिष्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भूर्भो स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसुतः प्रासाभिः ओम भूतिविरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आगार होमान्ते स्वरमन्तरिवर्यातनुनात् प्रायश्चार्थम् अतो देवाय वैष्णवं होष्ये ऐते नमनिस्वा नमते नमनिस्वा सरस्ते नमनिस्वा देवसुतः पुष्पा ओम अतो देवाः वन्दनत विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रेधानदेवदं समूढमस्य भागं श्रेय स्वाहा त्रीणि पदावचक्रमे विष्णुर्गोपादाभ्यः तथा धर्माणि धारयन् स्वाहा विष्णोः कर्माणि वसुदेतोः वृतानि वसुसे इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं वरं सदा वसन् सूर्यः दिवि वचक्षुरादग् स्वाहा तद्विप्रासो पुण्यवो जार्ध्रभागं तत्सविन्दते विष्णोर्जत्रं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भूर्भो स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासाभिः जौवनपुयागमुसेसिनतडु
कामस्य तृप्तिमानन्दं तस्याग्निभाजयो माः मोदः प्रमोद आनन्दः मुष्कयोर्नितस्वः तृत्यैव काम्यस्य तृप्याणि दक्षिणानां प्रतिगृहे घृणाहि घृतवती सवितराधिपत्यैः पयस्सतीरन्तिराशानोऽस्तु भ्रवादिशां विष्णुपत्निहोरास्येषानासातो यामनोता बृहस्पतिर्मातरिस्रोतवायुस्सन्धवाना माता अधिनो गृह्णन्तु इष्टम्बो दिवो वरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी श्रोतस्मार्तादिकं कर्मणिखिलं मेणसूत्रदं तस्मै समस्तवेदार्थविदे विघ्नसे नमः हृदस्मृतिर्दे पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तितकं शुद्धं वन्दे श्रीविघ्नोर्नवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या परिशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमाणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजवायुवाकाशाहङ्कारमहदव्यक्ताक्षसप्ताभरणीरावृते अस्मिन् महतिब्रह्माण्डे आधारशक्तिश्रीवराहकुर्मानन्दाष्टदिग्गजोपरि अतल वितल सतल नितल प्रतल महातल सातल तल अतल सप्तपातालाक्ष सप्तलोकानां ऊर्ध्वभागे भूलोक भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षड्लोकानाम् अधोभागे महानारायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्ड सुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवती इत्यष्टदेवपुरी विराजिते इन्द्राग्नेयमनिरुदिवर्णवायुकुभेरीशानाख्याष्टलोकपालक परिपालिते लोकालोकजलवलयिते लवणेक्षुसरासर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुचक्रौञ्च शाकदान्मले पुष्कराकाक्ष सप्तद्वीपद्वीपते माहेन्द्रमलय सह्यदृष्टमदृक्तमद्विन्द्यपर्यात्राख्य सप्तकुलपर्वत विराजिते भारत किंपुरुषहारेणावृतभद्राश्वकेतुकमालकरमणकगुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 विस्तीर्ण भूमण्डले 1,00,000 विस्तीर्ण जम्बोद्वीपे दंडकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्मसु इह जन्मनि च एतक्षणपर्यन्तं बाल्ययौवन कौमार वार्धिकेषु रहति प्रकाशे च आवृत्तानावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंशानां मातृवंशानां सर्वेषां पितॄणां कुम्भीवाकलोहितरामात् संघातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तलैश्वर्यमण्डलपर्यन्तं कृतराशेर्वर्षास्त्रावसाने एकैकतलापकर्षणक्रमेण सर्वराष्ट्रपकर्षणसंहितकाले श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणीकृत अग्निष्टोमात्राप्ताप्तोर्यामशान्तवनवाजपेयपौण्डरीकाश्वमेधादि शतक्रतपुण्यफलावाप्त्यर्थं आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्यूह अंतर्यामी अच्छावतारस्वरूपरूपणैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टादिविरक्तग्रह कन्यादानकल्पोक्त कन्यादान महादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याण गुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदा पद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गीरबृहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्वित भारद्वाजगोत्रोद्भवस्य परव्यूहोऽन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणोर्नप्त्रे आङ्गीरबृहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात्
उत्पत्तिस्थितले कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गीरस बारहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायण शर्मणः पुत्राय आङ्गीरस बारहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय कौस्तुभालंकृताय दिव्यपीतांबरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिंत्य दिव्याद्भुत नित्ययौवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुस्सामधर्वण सकल वेदाध्यायिनीं भार्गवच्चवनाप्नुवान और्ववैदुल पंचार्षे पुराणित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अनंतगुणात्मिकां भृगो संकल्पतनयां भार्गवीं उत्तर फल्गुनी नक्षत्रे कन्या रासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि ऋग्यजुस्सामधर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणैध्रुव त्रयार्षे प्ररान्वित काश्यपसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना संसेवित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं कश्यप प्रजापतेः संकल्पतनयां काश्यपीं रेवती नक्षत्रे मीनरासु जातायां श्री भूदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैरुदां दास्यां विष्णवे तुभ्यं ब्रह्मलोकं जिगीर्ष्य सालङ्कृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रयच्छामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा साद्गुण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु।
प्रजापतिस्त्वमुखं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुता अथ सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेदवस्यता सौभाग्यमत्वयि दत्त्वा जातास्तं विपरेतन श्रिये जातश्रियानिर्याय श्रियं वयोतिर्भ्यो दाति श्रियम्बसानामृतत्वमायन् भवन्ति सत्या समिधां दद्रोः श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो नुरुन्धन्तु सुमुहूर्तोऽस्तु प्रजापतिस्त्वमुखं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुता अथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेदवस्यत सौभाग्यमत्वयि दत्त्वा याधास्तं विपरेतन मेधिनी देवी वसुन्धरी स्यादुसुधा देवी वासवीः ब्रह्मवर्चसः पितॄणां श्रोत्रं कर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो नुरुन्धन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु చూచి నీ పెళ్ళికి సోవాన పాడేముగాక నీ చేతలిట్టివని మేమించగలమా చూచి నీ పెళ్ళికి సోవాన పాడేముగాక నీ చేతలిట్టివని మేమించగలమా చూచి నీ పెళ్ళికి సోవాన పాడేముగాక నీ చేతలిట్టివని మేమించగలమా अग्नि तपथमो देवतानागं सोहस्य प्रजामृतं भाषात् तदेकं राजावरुणं मन्यतामधेगो स्त्रीपत्नोन्नरोधा स्वाहा इमं मे वर्णस्य देहमद्वाचमृया त्वां वसुराचके स्वाहा तत्त्वाजां ब्रह्मणा वन्दमानसाशाः तेजमानोभिर्भिः अहेडमानवर्णे हवोदर्शं समान आयुप्रमोषि स्वाहा तन्नाग्नेवर्णस्य विद्वान् देवसेडवयाश्चेष्टाः यजुष्टो वन्यतमस्सोहिजानं विश्वाद्वेषागं सुप्रमुक्त्यस्वाहा तत्तन्नाग्ने मो भवति नेदुस्यास्यावसोऽव्यष्टौ अवयक्षणवर्णगमराणो विहिमृडिगं सुहोनियधि स्वाहा त्वमग्ने अयास्यासन्मनसायितः अयासन् हव्यमूषे यानो देहि वे जग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भो स्व स्वाहा अदे नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासाभिः ओं भूवद्भुरोक्ष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होषे अदे नमनिस्वा नमते नमनिस्वा सरस्ते नमनिस्वा देवसवितः इमां लाजान्तिवाज्यो विहार्य इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम्
यन्नार्यवब्रूते अग्नौ लाजानः वन्ति दीर्घायुरस्तरे पतिरे दन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोहितेनागुमृतेनोत्तर्जन्यस्य सुष्मेण दस्थामृतागम् अनु विश्वावदत्तया वयं धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानौपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरनुमन्यताम् यन्नार्यबभ्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरे पतिरे दन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषो दोषधीनागुमृतेनोत्तर्जन्यस्य सुष्मेणोदस्थामृतागं हनु विश्वावुदत्वया वयं धारावदन्या इव अतिगाहे महित्षः इमां लाजानौपामि समृद्धिकरणान् मम तुभ्यन्तु संवरणां सदग्निरनुमन्यताम् यन्नार्यबभ्रूते अग्नौ लाजानौवन्ति दीर्घायुरस्तरे पतिरे दन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषो दोषधीनागुमृतेनोत्तर्जन्यस्य सुष्मेणोदस्थामृतागं मनु विश्वावदत्वया वयं धारावदन्या इव अतिगाहे महित्षः ओम भूस्वाहा ओम भूस्वाहा ओम स्वस्वाहा ओम भूर्भुवस्वाहा अयते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसुतः प्रासावीः ओम भूतुरत्युष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं लाजहोमान्ते सर्वन्तर्वर्यातरणात् प्रायश्चात् समतो देवादिवैष्णवं मोषे अयते नमन्यस्वा नमते नमन्यस्वा सरस्ते नमन्यस्वा देवतपस्वा अतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रेधानि देवतं समूढमस्वागं श्रे स्वाहा त्रीणि पदावचक्रमे विष्णुगोपादाः अभ्यादधर्मान् धारयन् स्वाहा विष्णोः कर्माणि प्रसेदोः प्रधानस्येन्द्रस्य जसगा स्वाहा तद्विष्णोः परं पदं सदा संसूर्यः देवचक्षादग स्वाहा तद्यप्रासो विण्णवोजार्धभागं तस्मिन् दे विष्णोरुत्तरं पदग स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भुवः स्वाहा अयते नमगस्थाः नमते नमगस्थाः स्वस्ते नमगस्थाः दिशप्रासाभिः ओं भूतिविरोत्यां श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं कमलसाफलसिद्धं पुरुष्टातन्त्रं करिष्ये तेन निस्वानतेन मनस्वासरस्तेन मनस्वादिभेदप्रसवा ओं यदस्सकर्मणोतिरिदं विद्यानेन महाग्रमग्निसुष्टशतार्थं करोतु स्वाहा अग्निः सुष्टगते स्वतः कामानागसमतरित्रे स्वाहा अग्निः स्वाहा अग्निर्नादाय स्वाहा अग्निर्नपते स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवाणाष्टं देवतमस्मै स्वाहा अग्निः सुष्टगते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा जन्मात्मनम् इन्दाभूदग्निस्तत्तनरः जातवेदावशिष्टे स्वाहा पुनरग्निचक्षुरात्मनेन्द्र बृहस्पति पुनर्मेश्वाजं जक्षात्मुक्षो स्वाहा इष्टेभ्यः स्वाहा वसिष्ठेभ्यः स्वाहा भेदन्दृष्टे स्वाहा निष्कृते स्वाहा देवराध्यै स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्धे स्वाहा समृद्धे स्वाहा सरसमृद्धे स्वाहा आश्रायतमत्याश्रायतम षट्कृतमत्तिनो तञ्चग्नि यदो सहिदेमे स्वाहा समिदस्तेजस्तेजमे देहि स्वाहा इमस्देमे प्यर्मे बाय स्वाहा सरस्देमे चक्षुमे बाय स्वाहा सोमस्देमे चित्तमे बाय स्वाहा वायोर्धेमे प्राणान्मे बाय स्वाहा ब्रह्मणोदीमे बुद्धिमे बाय स्वाहा सप्तदे अग्नि समिद सप्तेफा सप्तश सप्ताम प्रियाणि सप्ताहोत्र सप्तात्वा इंति सप्तयोनिरावर स्वागतेन स्वाहा अग्निर्भक्तं वेदर्भक्तं देवर्भक्तं पृथिवीभक्तं ओषधवनस्पतिगन्धर्वा शेषे भक्तः स्वाहा अग्निजीर्णं वेदजीर्णं देवजीर्णं पृथिवीजीर्णं ओषधवनस्पतिगन्धर्वा सरसे जीर्णः स्वाहा सप्तते अग्नि समिद सप्तैक्वा सप्तर्षे सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्ता जिन्ति सप्तयोनिरावृण स्वागतेन स्वाहा तदान विद्वानुष्टप्रतेन पौर्णमातिञ्जय मनसा प्रजापतये स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो द्विस्त्रिपदो ब्रह्माद्यास्त्रिपन्ताम् ओषधि वनस्पतिगन्धर्वा सरस्वतीत्रिपन्ताम्
दक्षप्रदामः प्रदामः साक्ष्यमस्तत्रिप्यन्ताम् ऐतेनमग्रस्ताः नुतेनमग्रस्ताः सस्तेनमग्रस्ताः देवतप्रासाभिः पवित्रमस्य पवित्रं मे भूयात् स्वाहा पूर्णमति पूर्णमयी तेजोक्षमा मे स्वाहा राजाः नागेभ्यो माध्यन्तां दक्षिणतः पदिपण्या पश्चिमतः पदिपण्या उत्तरतः पदिपण्या पश्चिमतः विष्णुसंसि दक्षिणतः विष्णुसंसि पश्चिमतः विष्णुसंसि सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्षाम् आप्यायन्त्वामिति जुहोति आप्यायन्त्वामा भवोषधयो मृदां पशदयश्च दिवं गच्छ ततो नो रुष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः आदित्यस्य नमः त्र्यायुषं यमदग्निः कत्रपत्रस्यायुषं तत्रेवानानां त्र्यायुषं कन्यास्त्र्यायुषं दीर्घायुत्वाजा बलाजा शताजा त्र्यायुषं दीर्घायुत्वाजा बलाजा शताजा शतञ्च वर्तसे त्र्यायुषम् आबोहिष्ठामयोभोक्तानुभूर्जेदादना महेर्णाय चक्षुरे यवपश्चोतमातस्तस्य भाजदेनः मातरः तस्मारङ्गमाभूयश्चुवायुमुदा आपोजनेधाजनः यत्तेऽग्नेते दस्येनाहं तेजस्वे भूया सम्यक्तेऽग्नेवर्चस्वेनाहं वर्चस्वे भूया समस्तेऽग्नेहरस्तेनाहं हरस्ते भूयासं मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियेन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योऽघ्राजो ददातु वृद्धात्मना प्रतिस्वभावात् करोमि यद् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणेन्नः सोमान्नः भासानं प्रवेशयामि सर्वं श्रीभुवनिरासमे श्रीनिवासार्पणमस्तु।
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ